स्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरण सेवा अनासक्तं चित् त विष्णो कुरुदयां भवत्पादाम्बोजस्मरणरसिको नाम निवगान् अहं गायङ्गायं कुखचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौ गप्रशमनदशा नाम कियती न के के लोकेऽस्मिन् अनिशमयि शोका भी रखिता का बावत बक्ता मुक्त क्ता सुखगतिमसक्ता विदधते मुनि प्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्बोजस्मरण विरुजो नारदमुखाः चरन्ति श सतत परिनिर्बात परचेत् चेत् सदानन्दाद्वैतप्रसर परिमग्ना किमपरम् भवद्भक्तिपीता बावत भवतु मम सैव प्रशमयेत् अशेषक्लेशौ न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनम् नैगमवचो भवेन्मिथ्या रत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारुढा चेत् अखिल पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतम् दिशति किमतः प्रात्यमपरम् कुरु कुरुचरणयुग्मम् धृतरसं भवेत् क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोकेनयन नयनमतते पादतुलसी परिग्राणी ग्राणम् श्रवणमपि ते चारुचरिते। प्रभूता दिव्यादिप्रसवचलिते मामकहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदयात् उदञ्च रोमाञ्चो गलितबहु कर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेकादीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत् स्ने सोखं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगदबारं प्रशमयन् भवद्भक्तो मां कंसदमन किमुक्तैर्भूयोभिस्तव करुणा यावदुदयात् अहं तावद् देव प्रहित प्रलपितः पुर ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिर्वक्तम् नतिनुतिनिषेवा विरचयन् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द